चादयो असत्वे प्रादयः निपातेका जनाः। तर्हि चादयो असत्वे प्रादयः इति सूत्रद्वयं किं करोति? आम्, निपातसंज्ञा नहीं, चादयो असत्वे प्रादयः च विचिन्त्य वदन्तु। प्रगृह्य संज्ञा करोति अथवा निपात संज्ञां विदधाति? अस्तु, प्रगृह्य संज्ञा विधायकं सूत्रं किं भवति पुनः? आम्, निपात एका जनाङ् इति प्रगृह्य संज्ञा विधायकं सूत्रं भवति। तेन कस्य प्रगृह्य संज्ञा विधीयते? निपात आम् आंग वर्ज एकाच निपातानां प्रगृह्य संज्ञा विधीयते। पुनः आंग इत्यस्य ङित्वं कुत्र भवति कुत्र च न भवति इति अस्माभिः चर्चितम् आसीत्। अस्तु, तर्हि एतत् सूत्रं स्पष्टं खलु? निपात एका जनाङ्। अस्तु, वदन्तु। निपात एकाजनाङ् सूत्रानुसारेण च इत्यस्य निपात संज्ञा भवति खलु, प्रगृह्यमपि भवति? नहीं, निपात एका जनाङ् इति सूत्र दिशा प्रगृह्य संज्ञा भवति। चादयो असत्वे इत्यनेन निपात संज्ञा। जी आम्, तर्हि च इत्यस्य प्रगृह्य संज्ञा भवति खलु? आम्, भवति। तर्हि ततः परं यदि पठ् आगच्छति तर्हि तु सन्धिकार्यं न भवति एव, न भवेत् इत्युक्ते आम्, यत्र प्रगृह्य संज्ञा अस्ति प्रगृह्यनन्तरम् अच् अस्ति चेत् प्रकृतिभावः भवेत् चेत्, किन्तु आम्, तदहं वदिष्यामि। इदानीम् अहं तत्र किम् अहं श्वः वदिष्यामि एतस्य विषये स्पष्टतया। अस्तु, श्वः वदिष्यामि। पुनः प्रादयः इत्यस्यापि प्रयोजनं वक्तव्यम् अस्ति, किन्तु तदपि श्वः वदिष्यते। अस्तु, अद्य पाठमग्रे सारयामः। इदानीम् ओत् इति सूत्रम् अस्ति। अस्तु, किं सूत्रम् अस्ति? ओत् इति सूत्रम् अस्ति। ओत् एकपदात्मकम् एव सूत्रमिदम्। अस्तु, अत्र निपात एका जनाङ् इत्यनेन निपात इत्यस्य अनुवृत्तिः आयाति। निपात इति पदम् अनुवर्तते। पुनः लुत प्रगृह्य इदुदे द्विवचनं प्रगृह्यम् इत्यतः प्रगृह्यम् इत्यनुवर्तते। अस्तु, प्रगृह्यम् इत्यनुवर्तते। अस्तु, तर्हि निपात प्रगृह्यम् ओत् इति पदत्रयम् आगतम् अस्माकं पार्श्वे। एवं प्रकारेण ओत् इति निपात इति पुनः प्रगृह्यम् इति च पदत्रयम्। पुनः अत्र ओत् इति निपात इत्यस्य विशेषणं भवति। कस्य विशेषणं भवति? ओत् इति निपात इत्यस्य विशेषणं भवति। अस्तु, तर्हि विशेषणं तदन्तस्य बोधकं भवति खलु? अतः कः अर्थः? आम्, तर्हि ओत् इत्यस्य कः अर्थः भविष्यति? आम्, ओदन्तः। अस्तु, तर्हि ओदन्तः। पुनः निपात अस्ति, ओदन्तः निपातः। प्रगृह्यम् अस्ति चेत् अत्र प्रगृह्यः इति विशेषणानुसारम् प्रगृह्यः इति। एवं लिङ्गविपरिणामः अत्र भवति। क्वचित् अस्माभिः विभक्तिविपरिणामः दृष्टः खलु? विभक्तिविपरिणामः दृष्टः, यथा पञ्चम्यन्तं पदम् अनुवर्तते, षष्ठ्यन्ततया विपरिणमते। अस्तु, एवं अस्माभिः विभक्तिविपरिणामः तत्र दृष्टः वर्तते, किन्तु अत्र लिङ्गविपरिणामः भवति। अस्तु, तर्हि अस्य ओत् इति सूत्रस्य अर्थः भवति ओदन्तः निपातः प्रगृह्यः भवति इति। ओदन्तः निपातः प्रगृह्यसंज्ञकः भवति इति। पुनश्च अत्र निपातपदेन तदेव सूत्रद्वयं स्वीकार्यं। चादयो असत्वे प्रादयः, अनेनैव निपातसंज्ञा क्रियते खलु? अतः चादिगणा दृष्टा भवद्भिः, मया समवाये प्रेषिता आसीत्। तत्र ओदन्त निपातः दृष्टः वा? ओदन्त चादिगणे ओदन्तानां केषाञ्चन पाठः आसीत् वा? अस्तु, तर्हि तेषाम् एव ओदन्त निपातानां यदा चादिगण पठिताः ओदन्त शब्दाः
यदि असत्वार्थकः तदा तस्य निपातसंज्ञा भवति। पुनः यदा निपातसंज्ञा भवति तदा ओदन्तस्य निपातः प्रगृह्यसंज्ञा भवति। अतः ओदन्तः निपातः प्रगृह्यः इति ओत् इति सूत्रस्य अर्थः भवति। अस्तु, ओदन्तः निपातः प्रगृह्यः, ओदन्तस्य निपातः प्रगृह्यसंज्ञा भवति एवं प्रकारेण। अस्तु, तर्हि ओदन्तनिपाताः कति सन्ति इति चेत् 6 सन्ति प्रायः। एतत् अहो, पूर्वं तु ओ अस्ति, ओ इत्यपि निपातः अस्ति, पुनः आहो इति एकः ओदन्तनिपातः, पुनश्च उताहो इति। एतस्य सर्वस्य अर्थः श्वः वदिष्यते अथवा लप्स्यते चेत् वदिष्यामि। अस्तु, उताहो, हो, केषाञ्चन तु प्रयोगे अस्माभिः प्रयोगः क्रियते, यथा अहो अस्ति। अहो इत्यस्य तु प्रयोगः अस्माभिः दृश्यते, बहुधा दृश्यते, अथो। अस्तु, एवं प्रकारेण 6 ओदन्त निपाताः सन्ति। ओकारः अपि ओदन्तः कथम्? ओकारः तु ओकारः, किन्तु अस्य ओदन्तत्वं कथं स्वीक्रियते? आम्, व्यपदेशिवद् भावेन। अस्तु, तर्हि एते ओदन्त निपाताः भवन्ति। यदा असत्वार्थकाः भवन्ति तदा ओदन्त निपाताः इति उच्यन्ते। पुनः पश्यन्तु, एतत् ओ इति यद् वर्तते तस्य तु निपात एकाजनाङ् इत्यनेन प्राप्तम् आसीत् खलु। यतोहि एकाच वर्तते, पुनः निपात अपि अस्ति, अतः निपात एकाजनाङ् इत्यनेनैव अस्य प्रगृह्यसंज्ञा प्राप्ता आसीत्। किन्तु एतेषां कृते विशिष्य, एतेषां कृते पुनः अत्र हो अस्ति। अस्तु, एतस्यापि प्रायः हो इत्यस्यापि निपात एकाचनाङ् इत्यनेन, यतोहि अत्रापि एक एव अच् वर्तते। पुनः एते अवशिष्टाः, एतेषां कृते ओत इति सूत्रं विशिष्य निर्मितम् अस्ति। अस्तु, यतोहि एते एकाचिन सन्ति, तथापि एतेषाम् अस्माभिः प्रगृह्यसंज्ञा इष्यते। अथो इति एकाच नास्ति खलु, अत्र अचद्वयम् अस्ति, अ ओ। अस्तु, तथैव अहो इति एकाच नास्ति, तथैव उताहो इति एकाच नास्ति, आहो इति एकाच नास्ति। एवं प्रकारेण एतेषाम् एकाच्त्वाभावात् निपात एकाजनाङ् इत्यनेन प्रगृह्यसंज्ञा प्राप्ता नासीत्। पुनश्च एतेषां प्रगृह्यसंज्ञा अस्माभिः अपेक्षिता, अतः एकम् इतोपि सूत्रं कृतम् आचार्येण, ओत् इति। अस्तु, तर्हि ओत् इति सूत्रेण ओदन्त निपातस्य प्रगृह्यसंज्ञा क्रियते। अस्य अर्थं पश्यामः चेत् ओदन्तो निपातः प्रगृह्यः स्यात्। स्पष्टमस्ति खलु? स्पष्टं खलु? इत्युक्ते ओदन्तः निपातः, ओत् इति निपात इत्यस्य विशेषणम् अस्ति, अतः विशेषणं तदन्तस्य बोधकः भवति। एवं प्रकारेण ओदन्तः निपातः, निपात इत्यस्य विशेषणं किम्? शेखरजी वदन्तु। शेखरजी, हरि ओम्, श्रूयते? इत्युक्ते ओत् इति कस्य विशेषणम् अस्ति वदन्तु। आम्, तर्हि कः अर्थः भविष्यति ओत् इत्यस्य? विशेषणं कस्य बोधकः भवति? तदन्तस्य। आम्, तर्हि ओत् इत्यस्य कः अर्थः भविष्यति? शीघ्रं शीघ्रम्। ओत् निपात पदस्य विशेषणम् अस्ति, शीघ्रं वदन्तु शेखरजी। ओदन्त भविष्यति खलु, अतः ओदन्तः निपातः प्रगृह्यः भवति इत्येव अस्य अर्थः। कश्चन विशेषः नास्ति अत्र। अस्तु, सम्यक् वा? स्पष्टं खलु? अस्तु, अग्रे चलामः। अस्य उदाहरणं दत्तम्, अहो ईशा। उदाहरणम् अस्ति अहो पुनः ईशा। अस्तु,
अहो इत्यस्य प्रगृह्यसंज्ञा भविष्यति। कथम्? अहो इति चादिगणे पठितः। अस्तु, पुनः द्वितीयं किम्? असत्त्वार्थकः अपि। अतः केन निपातसंज्ञा भविष्यति? आम्, चादयो असत्त्वे इत्यनेन कस्य? अहो इत्यस्य निपातसंज्ञा भविष्यति। पुनश्च अस्य निपातस्य अन्ते कः वर्णः अस्ति? ओकारः। अतः ओदन्तनिपातः अस्ति खलु? ओदन्तनिपातः जातः। ओदन्तनिपातस्य का संज्ञा भवति? केन सूत्रेण? अस्तु, तर्हि प्रगृह्यसंज्ञा जाता। इदानीं प्रगृह्यसंज्ञकम् अस्ति अहो इति। अस्तु, पुनः अच् अस्ति, तर्हि किं कार्यं भविष्यति अत्र? प्रकृतिभावः भविष्यति। केन सूत्रेण? आम्, प्लुतप्रगृह्य अच् नित्यम्। तर्हि अहो ईशा एतदेव रूपं भविष्यति अत्र। सम्यक् खलु? अस्तु, अग्रे चलामः। तर्हि ओत् इति सूत्रे प्रायः एतदेव दत्तमस्ति। पुनः अस्ति सम्बुद्धौ शाकल्यस्य तावनाशे। किं सूत्रमस्ति? सम्बुद्धौ एतत् सप्तम्यन्तं पदम्। शाकल्यस्य तावनाशे। एतत् सूत्रं किञ्चित् अवधानेन अध्येतव्यम्। अस्तु, अत्र सम्बुद्धौ इति एकं पदमस्ति, सप्तम्यन्तं पदम्। अस्तु, का विभक्तिः अत्र? सप्तम्यन्तं पदमिदं। पुनः अस्ति शाकल्यस्य। किमस्ति? किमिति? सम्बुद्धौ। अस्तु, सम्यक् खलु? सम्बुद्धौ अस्ति, पुनः शाकल्यस्य तावनाशे इति अस्ति। शाकल्यस्य इति वर्तते, शाकल्यस्य पुनः इतौ पुनः अनाशे। अस्तु, एवं प्रकारेण अस्य सन्धिविच्छेदः भवति। शाकल्यस्य इतौ अनाशे। एतत् मार्जयामि इदानीम्। एतत् मूल्य दत्तम्, अतः ततः पश्यन्तु। अस्तु, सम्बुद्धौ अस्ति, शाकल्यस्य अस्ति, पुनः इतौ अस्ति, पुनः अनाशे अस्ति। शाकल्यस्य इत्युक्ते शाकल्यदिशेः मते भवति एतत्। अस्तु, एतत् तु अस्माभिः ज्ञायते खलु? शाकल्यदिशेः मते एव एतत् कार्यं भवति। यत् किमपि सम्बुद्धौ शाकल्यस्य तावनाशे इति सूत्रेण विधीयते, तत् कार्यं शाकल्यदिशेः मते अस्ति। अतः एतदपि कार्यं कीदृशं भविष्यति? वैकल्पिकं भविष्यति। वा इति लेखितुं शक्यते। वैकल्पिककार्याय वा इति लेखितुं शक्यते खलु? तर्हि सम्बुद्धौ अस्ति। सम्बुद्धौ इत्यत्र निमित्तसप्तमी वर्तते। निमित्तसप्तमी अस्ति अत्र। अतः सम्बुद्धिनिमित्तकस्य, सम्बुद्धौ इत्यस्य अर्थः कः भविष्यति? सम्बुद्धिनिमित्तकस्य। इदानीं सम्बुद्धि किम् इति अस्माभिः ज्ञास्यते। सम्बुद्धिनिमित्तकस्य। अस्तु, सम्बुद्धौ इत्यस्य अर्थः भविष्यति सम्बुद्धिनिमित्तकस्य। पुनः सम्बुद्धिनिमित्तकस्य अत्र अनुवृत्तिः भवति प्रायः। पश्यन्तु, ओत् इति सूत्रेण अत्र ओत् इत्यस्य अनुवृत्तिः भवति। अस्तु, एतानि पदानि सन्ति। पुनः अत्र ओत् इति सम्पूर्णमपि सूत्रम् अनुवर्तते, अतः ओत् इति आगच्छति। अस्तु, ओत् इति
पदम् आगच्छति। पुनश्च ईदूदे द्विवचनं प्रगृह्यम् इति सूत्रेण अत्र प्रगृह्यम् अपि आगच्छति। प्रगृह्यम् इति पदं संज्ञापदम् अस्ति खलु, संज्ञाविधायकम् अस्ति। अतः अनेन सूत्रेणापि प्रगृह्य संज्ञा क्रियते। अस्तु, एषा संज्ञा अस्ति। अतः सम्बुद्धौ शाकल्यस्य तावनांशे इति सूत्रेणापि प्रगृह्य संज्ञा क्रियते। कस्य च क्रियते? सम्बुद्धिनिमित्तकस्य। पुनः ओत् इति अस्ति। ओत् इति सम्बुद्धिनिमित्तकस्य इत्यनेन सह सम्बध्यते। अस्तु, अतः सम्बुद्धिनिमित्तकस्य ओकारस्य इत्यर्थः भवति। ओकारस्य। अत्र पश्यन्तु, अत्र ओत् इत्यस्य ओदन्त इत्यर्थः न भवति। न भवति खलु? किमर्थं न भवति इति कश्चन वक्तुम् इच्छति? विशेषणं नास्ति, अपि तु विशेष्यः अस्ति। यदि पश्यामश्चेत् सम्बुद्धिनिमित्तकस्य ओकारस्य इति वक्तव्यं चेत् ओत् इति विशेष्यमस्ति। अस्तु, सम्बुद्धिनिमित्तकस्य ओकारस्य। पुनश्च अनार्षे इतौ, अनार्षे इतौ च इति पदद्वयम् अस्ति। एतद् द्वयमपि पदं सप्तम्यन्तं भवति। अस्तु, इतौ इत्यस्य इतौ इत्यत्र सप्तमी अस्ति। अतः इति शब्दस्य सप्तम्यन्तं रूपम्, इति शब्दस्य सप्तम्यन्तं रूपमिदम्। अतः इति शब्दे परे इति वक्तुं शक्नुमः, अथवा इति परे, इति शब्दे परे इति स्पष्ट प्रतिपत्तये वदामः। शब्दे परे। पुनः कीदृशे इति शब्दे परे चेत् अनार्षे इति शब्दे परे इति उच्यते। अनार्षे इत्युक्ते आर्षः भवति वैदिकः। आर्षः कः? वैदिकः। वेदे भवः इत्युक्ते आर्षः इति रूपं निष्पद्यते। पुनः न आर्षः, यः वेदे न जायते इत्युक्ते अवैदिके। अनार्षे इत्यस्य कः अर्थः? अवैदिके इत्यर्थः। अतः पश्यन्तु, एतावता सम्बुद्धिनिमित्तकस्य ओकारस्य अनार्षे इत्युक्ते अवैदिके इति शब्दे परे प्रगृह्य संज्ञा भवति। एवं प्रकारेण सूत्रार्थः आगच्छति। प्रथमांशः अयं। पुनः सम्बुद्धिनिमित्तकस्य ओकारस्य अनार्षे इतौ, द्वितीयखण्डः अयं भवति। अनार्षे इतौ पुनः प्रगृह्य संज्ञा भवति। पुनश्च इयं संज्ञा कस्य मते भवति चेत् शाकल्यस्य मते भवति। कस्य मते भवति? शाकल्यस्य मते भवति। अतः विकल्पेन सम्बुद्धिनिमित्तकस्य ओकारस्य अवैदिके इति शब्दे परे विकल्पेन प्रगृह्य संज्ञा भवति इति आयाति। अस्तु, एतत् किञ्चित् एतत् स्पष्टं वा अथवा अर्थः लेखनीयः? अर्थः एतत् अहं वदिष्यामि इदानीं। सम्बुद्धिनिमित्तकं किं, पुनः सम्बुद्धि नाम का इत्यपि ज्ञेयम् अस्माभिः। अत्र पश्यन्तु एकक्षणम्। आम्, सम्बुद्धौ एतत् वाक्यरूपे एकवारम् आम् वदामि। अहं स्पष्टतया अत्र लेखिष्यते चेत् ज्ञास्यते। सम्बुद्धौ ओत् पुनः अनार्षे इतौ, अनार्षे इतौ। अस्तु, पुनः प्रगृह्य संज्ञा भवति इति तु ज्ञास्यते अस्माभिः। अस्तु, अत्र निमित्त सप्तमी अस्ति मया उक्तम्। अतः सम्बुद्धौ इत्यस्य कः अर्थः अस्ति? वदन्तु कृपया, वदन्तु। सम्बुद्धौ इत्यस्य कः अर्थः? सम्बुद्धिनिमित्तकस्य। अस्तु, निमित्तकस्य।
अस्तु पुनः ओत् इत्यस्य ओकारस्य अस्तु अनार्षे इत्यस्य अवैदिके अवैदिके पुनः इतौ इत्यस्य भवति इति शब्दे परे अस्तु एवम् आयाति आं वदन्तु किमिति किमपि न दृश्यते कस्मैश्चित् दृश्यते अहं दृश्यते। अस्तु नेक्स्ट समस्या स्यात् प्रायः अस्तु तर्हि सम्बुद्धौ सम्बुद्धिनिमित्तकस्य ओकारस्य अवैदिके इति शब्दे परे पुनः प्रगृह्यसंज्ञा क्रियते इति अस्माभिः ज्ञायते खलु प्रगृह्यसंज्ञा क्रियते पुनश्च विकल्पेन क्रियते यतोहि शाकल्यस्य इति पदमस्ति अस्ति खलु आम् तर्हि सामान्येन एतद् आयाति ओकारः अत्र भवतु अयम् ओकारः कीदृशः सम्बुद्धिनिमित्तकः भवतु एतत् स्पष्टीकरिष्यते इदानीं किन्तु इदानीं धैर्येण पश्यन्तु अत्र ओकारः भवेत् सम्बुद्धिनिमित्तकश्च ओकारः भवेत् पुनः अत्र इति शब्द परे भवेत् इति भवेत् पुनः अयम् इति शब्दः कीदृशः भवेत् अवैदिकः भवेत् एतेन किम् आयाति यत् वेदे अत्र इति भवति पुनः ओकारः अस्ति सम्बुद्धिनिमित्तकः भवतु असम्बुद्धिनिमित्तकः वा भवतु किन्तु तत्र प्रगृह्यसंज्ञा न भविष्यति एतदेव आयाति खलु अवैदिके इति शब्दे परे इत्युक्ते वेदे एवं भवति किमिति वदन्तु एवमस्ति अस्माभिः कथं ज्ञास्यते इति अवैदिका अस्ति भवान् इति वैदिका इति वेदं पठिष्यति खलु वेदे यः प्रयोगः आगतः तत्र इति वैदिकः अस्ति अस्तु पुनश्च यः लौकिकः प्रयोगः अस्ति यथा अहं वदामि इति शब्दः इत्युक्ते ओकार इति अहम् उक्तवती तर्हि वेदे तु अयं प्रयोगः नास्ति खलु लौकिकः प्रयोगः अयम् एतस्य कृते किम् अस्ति यदि तु प्रामाणिक आचार्याणां मतं स्वीकृत्य वयम् अङ्गीकुर्मः यत् एतत् अवैदिक इकारः अस्मिन् प्रयोगे अवैदिकः इकारः अथवा स्वयम् अन्वेषणं कृत्वा जानीमः अवैदिकः इकारः इति मार्गद्वयम् अस्ति अस्माकं पार्श्वे प्रायः प्रथमः मार्गः सर्वैः अवलम्ब्यते इत्युक्ते आचार्यैः यत्र उक्तं वैदिकः इकारः स वैदिकः अस्माकं कृते यत्र उक्तम् अवैदिकः इकार इति शब्दः तत्र अवैदिकः इति शब्दः अस्माकं कृते यतोहि वयं तावान् अस्माकं पार्श्वे वेदः उपलब्धोऽपि नास्ति पुनः अध्ययनशीलाः अपि इदानीं वयं न स्मः तावत् अस्ति अस्ति खलु शेखर्जी नैव किमर्थं वेदं सम्पूर्णम् अधीतं वा भवता इत्युक्ते तदेव वदामि इत्युक्ते वयं सर्वेपि एकः नास्ति तथा सर्वेपि तथा एव स्मः इत्युक्ते सम्पूर्णं वेदम् अधीत्य कुत्र कुत्र वैदिकः इति शब्दः इति ज्ञानापेक्षया वयं प्रामाणिक आचार्यस्य मतम् अङ्गीकुर्मः यत् अयं वैदिकः इति शब्दः अयं च अवैदिकः इति शब्दः तथा भवति खलु पुनश्च लोके यदा इति शब्दस्य प्रयोगः क्रियते तत्र तु अस्माभिः ज्ञायते खलु पुस्तक इति यदि किमपि यथावत् वक्तुम् इच्छामः चेत् इति शब्दः भवति तत्र भवति खलु शब्दं यथावत् वक्तुम् इच्छामः अग्नि इति तर्हि आनुपूर्वे बोधकः भवति खलु तथैव इति शब्दः लौकिकः सामान्येन अस्माभिः ज्ञायते किन्तु विशिष्य ज्ञेयं चेत् वेदाध्ययनं करणीयं तत्र द्रष्टव्यं कः प्रयोगः आगतः कः नागतः पुनः लोके इति शब्दस्य यदा प्रयोगः क्रियते तदा वयं वक्तुं शक्नुमः यत् सम्बुद्धिनिमित्तकः यदा ओकारः अस्ति पुनश्च अवैदिक इति शब्दः परे अस्ति इत्युक्ते लोके यदा इति शब्दस्य प्रयोगः क्रियते सम्बुद्धिनिमित्तक ओकारानन्तरं तदा अस्य ओकारस्य का संज्ञा भविष्यति प्रगृह्यसंज्ञा भविष्यति केन सूत्रेण सम्बुद्धौ शाकल्यस्य तावनाशे अस्तु अनेन सूत्रेण प्रगृह्यसंज्ञा भविष्यति किन्तु सा प्रगृह्यसंज्ञा वैकल्पिकी इत्युक्ते एकस्मिन् पक्षे प्रगृह्यसंज्ञा भविष्यति एकस्मिन् पक्षे न भविष्यति इति
अस्तु, पुनः इदानीम् अस्माभिः विचारणीयं सम्बुद्धिनिमित्तकं किम्? सम्बुद्धिनिमित्तकस्य ओकारस्य उक्तं खलु, अतः सम्बुद्धिनिमित्तकं किम्? सम्बुद्धिनिमित्तकस्य कृते अस्माभिः वक्तुं शक्यते सम्बुद्धि इति भवति संज्ञा। सम्बुद्धिः निमित्तीकृत्य निमित्तं मत्वा वा वदन्तु, मत्वा जायमानस्य इति अस्य अर्थः अस्माभिः कर्तुं शक्यते। इत्युक्ते सम्बुद्धिः निमित्तं मत्वा जायमानस्य ओकारस्य इत्युक्ते तादृशः ओकारः यस्य निमित्तं सम्बुद्धिः भवति। इदानीं सम्बुद्धिः किम्? पश्यन्तु, एकं प्रयोगं दर्शयामि, तत्र अस्माभिः सर्वं ज्ञास्यते। विष्णु इति रूपमस्ति। अस्तु, तर्हि विष्णु शब्दात् एषः स्मरिष्यते खलु, विष्णु शब्दः अस्ति। विष्णु शब्दस्य संबोधने अस्माभिः प्रयोगः करणीयः। अस्तु, तर्हि संबोधने च इति सूत्रमस्ति, तेन प्रथमा एव तत्रापि भवति। संबोधने भवति खलु, भवति। ये न जानन्ति तेषां कृते अग्रे एतत् स्पष्टतया वदिष्यते। अस्तु, अजन्त पुल्लिङ्ग प्रकरणे वयं सर्वं ज्ञास्यामः स्पष्टतया। तथा यत्र पश्यामः, अत्र सु इति आगतं, पुनः संबोधनम् अस्ति। एतत् संबोधने आगतं सु, पुनः एकं सूत्रम् अस्ति एकवचनं सम्बुद्धिः इति। किं सूत्रम् अस्ति? एकवचनं सम्बुद्धिः इति। अर्थात् सम्बोधनस्य यद् एकवचनं भवति तस्य सम्बुद्धिः संज्ञा क्रियते। सम्बुद्धिः नाम किम्? संबोधनस्य एकवचनं यद् भवति, द्विवचनं बहुवचनं सम्बुद्धिसंज्ञकं न भवति, किन्तु संबोधनस्य एकवचनं यदा तदा एकवचनं सम्बुद्धिः इति सूत्रेण तस्य का संज्ञा क्रियते? सम्बुद्धिसंज्ञा क्रियते। का संज्ञा क्रियते वदन्तु? आम्, सम्बुद्धिसंज्ञा क्रियते। तर्हि इदानीम् एतत् सम्बुद्धिः अस्ति, सु इति सम्बुद्धिः अस्ति। पुनश्च ह्रस्वस्य गुणः इति सूत्रम् अस्ति एकम्। ह्रस्वस्य गुणः इति सूत्रम् अस्ति। एतत् किं वदति? एतत् वदति ह्रस्वान्तस्य अङ्गस्य। इत्युक्ते अत्र उकारः ह्रस्वः दीर्घः वा? ह्रस्वः अस्ति खलु, अतः ह्रस्वान्तः अङ्गः अस्ति। यतोहि प्रत्ययः परे अस्ति। एतदपि वयं पठिष्यामः। एकं सूत्रम् अस्ति, यस्मात् प्रत्ययविधिस् तदादि प्रत्ययेङ्गम्। इत्युक्ते तदानीं विष्णु इत्यस्य अङ्गसंज्ञा भवति, पुनः ह्रस्वान्त अङ्गः अस्ति, अतः ह्रस्वान्तस्य अङ्गस्य गुणः भवति। इति केन उच्यते? ह्रस्वस्य गुणः इत्यनेन। किन्तु तेन एकम् इतोपि उच्यते, सम्बुद्धौ। अस्तु, किम् उच्यते? सम्बुद्धौ। ह्रस्वान्तस्य गुणः सम्बुद्धौ। इत्युक्ते सम्बुद्धि परे एव ह्रस्वान्तस्य गुणः क्रियते। तर्हि अत्र सम्बुद्धि संज्ञा कस्य अस्ति? सु इत्यस्य। केन सूत्रेण? एकवचनं सम्बुद्धिः। अनेन सूत्रेण आम्, तर्हि सु इति सम्बुद्धि संज्ञकम् अस्ति, अतः सम्बुद्धि परे अस्ति खलु। ह्रस्वान्तस्य अङ्गस्य सम्बुद्धि परे गुणः भवति इति उक्तम्। अयं ह्रस्वान्त अङ्गः पुनः सम्बुद्धि परे अस्ति, अतः अस्य गुणः भविष्यति।
पुनः भविष्यति चेत् किं रूपम्? ओकारः। ओकारः भविष्यति। तर्हि विष्णो इति। विष्णो इति। अस्तु, गुणः भवति सम्बुद्धि परे। विष्णु इति रूपं भवति। इदानीं पश्यन्तु, अस्य ओकारस्य निमित्तं सम्बुद्धिः अस्ति न वा? ओकारस्य कारणं सम्बुद्धिः अस्ति। निमित्तम् इत्युक्ते सामान्येन कारणं वक्तुं शक्यते। तर्हि ओकारस्य कारणं सम्बुद्धिः अस्ति खलु? अतः अयं सम्बुद्धिनिमित्तकः ओकारः इति वदिष्यामः वयम्। अस्तु, इत्युक्ते यत्र कुत्रापि ओकारः सम्बुद्धिसंज्ञां कारणं मत्वा आगतः अस्ति, स ओकारः कीदृशः भविष्यति? सम्बुद्धिनिमित्तकः ओकारः भविष्यति। स्पष्टं खलु इदानीं? स्पष्टः? आम्। तर्हि सम्बुद्धिनिमित्तकस्य ओकारस्य, इदानीम् एतत् ज्ञायते खलु अस्माभिः? सम्बुद्धिनिमित्तकस्य ओकारस्य, तादृशस्य ओकारस्य यस्य निमित्तं सम्बुद्धिसंज्ञकम् अस्ति, तादृशस्य ओकारस्य का संज्ञा भवति? प्रत्ययसंज्ञा भवति। कदा? अवैदिके इति शब्दे परे। अस्तु, एतत् स्पष्टं खलु? स्पष्टं खलु? कश्चन प्रश्नः अस्ति? प्रश्नः अस्ति? पृच्छन्तु। आम्। एकवचनं सम्बुद्धिः। एतत् सूत्रमस्ति। सम्बोधने च इति प्रथमं सूत्रम् आसीत्। सम्बोधने च इत्यनेन तत्र सु आगतं। पुनः एकवचनं सम्बुद्धिः। एकवचनं सम्बुद्धिः। सम्बुद्धिसंज्ञा क्रियते अनेन। अस्तु, पुनः ह्रस्वस्य गुणः। एतत् सूत्रत्रयम् आसीत् तत्र। अस्तु, स्पष्टं खलु? अस्तु, अग्रे चलामः। तर्हि अस्य उदाहरणं दत्तमस्ति विष्णु इति। एतत् मार्जयामि वा सम्पूर्णम्? विष्णु इति दत्तम् उदाहरणं। पश्यामः अत्र किमस्ति। विष्णु इति रूपम् अस्माभिः साधितम् इदानीं। विष्णु पुनः इति। विष्णु इति अत्र अवैदिकः इकारः। अस्तु, इति शब्दः कीदृशः? अवैदिकः इत्युक्ते लौकिकः प्रयोगः अस्ति अयम्। तर्हि विष्णु अयं सम्बुद्धिनिमित्तकः ओकारः अस्ति खलु? विष्णु इदानीं वयं दृष्टवन्तः। अतः सम्बुद्धिनिमित्तकः ओकारः। पुनः इति शब्दः परे अस्ति। अस्तु, तर्हि अस्य ओकारस्य का संज्ञा भवति? सम्बुद्धिनिमित्तकस्य आम् प्रगृह्यसंज्ञा भवति। केन सूत्रेण? सम्बुद्धौ शाकल्यस्ये तावनार्षे इति सूत्रेण। पुनः प्रगृह्यसंज्ञायाः किं फलम्? प्लुतप्रगृह्या सन्धिः न भवति। अस्तु, किन्तु अत्र पक्षद्वयम् अस्ति। एकस्मिन् पक्षे प्रगृह्यसंज्ञा भवति, पुनः एकस्मिन् पक्षे प्रगृह्यसंज्ञा न भवति। एतत् पक्षद्वयम् अस्ति खलु? यतोहि शाकल्यस्य इति उक्तमासीत्। अतः वैकल्पिक प्रगृह्यसंज्ञा केन सूत्रेण क्रियते? सम्बुद्धौ शाकल्यस्य तावनार्षे। अनेन वैकल्पिक प्रगृह्यसंज्ञा। यदा प्रगृह्यसंज्ञा भवति तदा विष्णु इति प्रकृतिभावः। सम्यक् खलु? प्रकृतिभावः केन सूत्रेण? एकवारम् इतोपि वदन्तु। कृतप्रगृह्या अचिन्त्यम्। पुनः यदा प्रगृह्यसंज्ञा न भविष्यति तदा प्रकृतिभावोऽपि न भविष्यति। सम्यक् खलु? सम्यक् अस्ति? तर्हि यदा प्रगृह्यसंज्ञा न भवति तदा यत्किमपि सन्धिकार्यं प्राप्तं तद् भविष्यति। तर्हि विष्णु इत्यत्र किं कार्यं प्राप्नोति?
आम् एचो अयवायावः इत्यनेन आम् तर्हि ओकारस्य स्थाने कः आदेशः विष्ण आव अस्ति खलु आव पुनः इति अस्तु विष्ण अव इति विष्ण इति एतदस्ति विष्णव पुनः इति एवमस्ति खलु इदानीम् एकं सूत्रम् अस्माभिः पठितम् आसीत् लोपः शाकल्यस्य इति स्मर्यते खलु तेन किम् उच्यते तस्य आम् लोपः शाकल्यस्य इत्यस्य नहीं लोपः शाकल्यस्य इत्यस्य का अर्थः भवति स्पष्टतया वदति वा कश्चन आम् अश् अस्तु अश् आसीत् खलु अवर्णपूर्वयोः पदान्तयोः यवयोर्लोपो वा अशि परे इति लोपः शाकल्यस्य इत्यनेन उच्यते तर्हि लोपः शाकल्यस्य इत्यपि वैकल्पिकं भवति खलु एकस्मिन् पक्षे लोपः भविष्यति एकस्मिन् पक्षे लोपः न भविष्यति यतोहि लोपः शाकल्यस्य इत्यपि साकल्यऋषेः मते आसीत् अतः वैकल्पिकं कार्यं करोति तर्हि अयं वकारः अत्र अकारः अस्ति वा आदौ वकारस्य आदौ अनकारोत्तरः अकारः अस्ति खलु तर्हि अवर्णपूर्वकः वकारः अस्ति पुनः पदान्तः अस्ति वा पदान्तवकारः अस्ति कथं यतोहि ओकारस्य स्थाने जातं विष्णु इति पदमस्ति अतः पदान्तवकारः अस्ति पुनः अश् प्रत्याहारे इकारः आगच्छति खलु अश् प्रत्याहारे आगच्छति अतः अस्य वकारस्य लोपः भविष्यति अस्तु यस्मिन् पक्षे लोपः तदा विष्ण पुनः इति अस्तु विष्ण इति रूपं भविष्यति कदा यदा लोपः भविष्यति पुनः लोपः शाकल्यस्य इति वैकल्पिकं कार्यं करोति अतः यस्मिन् पक्षे लोपः न भविष्यति तदा किं रूपं वर्णसम्मेलनं कुर्मः रूपम् आयाति किं रूपं भविष्यति विष्णविति विष्णविति अस्तु एवं प्रकारेण विष्णु इति विष्ण इति पुनः विष्णविति इति रूपत्रयम् अस्य भवति खलु एतत् आं वदन्तु अत्र यणः प्रतिषेधवाच्य इत्यस्य प्रवृत्तिः भविष्यति वा कुत्र इत्युक्ते यणः यण प्रत्याहारे कुत्र यण इत्युक्ते तत् तु संयोगान्तस्य लोपः आसीत् खलु अत्र संयोगः अस्ति वा अत्र मध्ये अकारस्य व्यवधानं नास्ति अतः संयोगः एव नास्ति संयोगसंज्ञा केन क्रियते आम् तर्हि अज्भिः अव्यवहितः हल् अस्तु तर्हि अज्भिः अव्यवहितः हल् यदि भवति तदानीमेव संयोगसंज्ञा तदानीमेव च यणः प्रतिषेधो वाच्य इति प्रवर्तते अस्तु किन्तु अत्र संयोगसंज्ञा एव नास्ति एवं प्रकारेण रूपत्रयम् आगतम् एतदेव अत्र दत्तमस्ति ग्रन्थं पश्यामः चेत् सम्बुद्धौ शाकल्यस्य तावनाशे इति सूत्रं लिखितं पुनः वृत्तौ लिखन्ति सम्बुद्धिनिमित्तकस्य ओकारः सम्बुद्धिनिमित्तक ओकारो वा अत्र षष्ठ्यन्तप्रयोगः न कृतः अपि तु प्रथमान्तप्रयोगः कृतः वर्तते सम्बुद्धिनिमित्तकः ओकारः वा प्रगृह्यः वा इति पदं कुतः आगतम् इति ज्ञातम् अस्माभिः वा इति पदं किमर्थम् आगतम् अत्र आम् शाकल्यस्य इति पदमस्ति अतः वा इति पदम् अतः सम्बुद्धिनिमित्तकः ओकारः वा प्रगृह्यः इत्युक्ते प्रगृह्यसंज्ञकः भवति कदा अवैदिके इतौ परे इति शब्दस्य सप्तम्यन्तं रूपमस्ति इतौ इति अतः अवैदिके इतौ परे इति पुनः अस्य उदाहरणं यच्छन्ति विष्णु इति पुनः विष्ण इति विष्णविति
ज्ञातं खलु किमर्थम् एतत् त्रयं दत्तं ज्ञातं खलु अस्माभिः अस्तु अग्रे चलामः तर्हि अस्माकम् अग्रिमं सूत्रम् अस्ति आं वदन्तु वदन्तु कृपया किमिति अत्र विष्णु इति रूपं भवति तर्हि सूत्रेण गुणस्तुति एतत् अस्माभिः चर्चितम् आसीत् खलु विष्ण इति अस्ति गुणसन्धिविधायकं सूत्रम् आद्गुणः इति अस्तु आद्गुणः स्वयमेव वदिष्यन्ति भवन्तः आद्गुणः पुनः एतत् पुनः लोपः शाकल्यस्य इत्यनेन लोपः कृतः लोपः शाकल्यस्य अस्तु तर्हि लोपः शाकल्यस्य इति सपादि भवति खलु कस्याध्यायस्य एतत् सूत्रमस्ति एतत् पश्यन्तु अष्टमाध्यायस्य प्रायः अस्ति खलु सपादिशास्त्रम् अस्ति एतत् त्रिपादिशास्त्रम् अस्ति इदानीं कश्चन वदिष्यति अत्र आद्गुणः किमर्थं न प्रवर्तते किं आम् पूर्वत्र सिद्धं तत् किं वदति सपादसप्ताध्यायं प्रति त्रिपाद्य सिद्ध इत्युक्ते क्षन्तव्या अत्र क्रमः लिखितः एषः सपादसप्ताध्यायी एषः च त्रिपादी अस्ति अस्तु त्रिषु पादेषु आद्गुणः नान्तर्भवति खलु अयं लोपः शाकल्यस्य त्रिपादी भवति इत्युक्ते सपादसप्ताध्याय इत्युक्ते सप्ताध्याय एकपादः अतः सप्तषु अध्यायेषु आद्गुणः आगच्छति सपादी अस्ति पुनः लोपः शाकल्यस्य इति त्रिपादी अस्ति सपादसप्ताध्यायं प्रति त्रिपाद्य सिद्धा इत्युक्ते आद्गुणः इति सूत्रं प्रति लोपः शाकल्यस्य इति सूत्रम् असिद्धम् अतः यदा आद्गुणः इति अत्र आगच्छति तर्हि अत्र किं पश्यति वकारं पश्यति यतोहि लोपः तु असिद्धः एव तस्य दृष्टौ अस्तु अतः आद्गुणः इत्यनेन पुनः गुणकार्यं न भवति स्पष्टं खलु स्पष्टमस्ति एतत् स्मरणीयं पूर्वत्र सिद्धमिति पुनः संयोगान्तस्य लोपः इति अस्ति पुनः यणं प्रतिषेधो वाच्य मध्ये मध्ये कुत्र कुत्र कस्य विषयः इति वयं प्रतिनित्यं तस्य अभ्यासं कुर्मः चेत् तस्य शनैः शनैः हृदयङ्गमः सः विषयः भविष्यति अस्तु अग्रे पुनः अग्रिमं सूत्रं पठामः मय उयो भोवा किमस्ति मय उयो भोवा वा एतत् सूत्रमस्ति एतदपि सूत्रं विकल्पेन कार्यं करोति इति वा इति पदं दृष्ट्वा अस्माभिः ज्ञायते अस्तु विकल्पेन कार्यं करोति पुनः मया अस्ति मया इति पञ्चम्यन्तं पदम् अस्तु पुनः उयः उयः वो इति वः इत्यस्य रूपम् वः अस्ति वः इत्युक्ते वकारस्य एकवचनान्तं रूपम् अस्तु पुनः उयः अस्ति इत्युक्ते उयः उय इत्यस्य षष्ठ्यन्तं रूपम् अस्तु एतदस्ति अस्माकं सूत्रं मय उयो भोवा इति सूत्रम् अस्तु अत्र एकं सूत्रम् अस्ति ङमो ह्रस्वादचि ङमुन् नित्यम् एतत् तस्मिन् इति निर्दिष्टे पूर्वस्य इत्यत्र तस्मिन् इति शब्द साधनकाले अस्माभिः किञ्चित् चर्चितमासीत् किन्तु एतत् इतः एव अचि किं सूत्रमस्ति ङमो ह्रस्वाद् अचि ङमुन् नित्यम् तत्र अचि इति पदम् अस्ति तदेव अचि इति पदम् अत्र अनुवर्तते अत्र इको यणचि इत्यतः अचि नागच्छति कुतः इति चेत् एतत् सूत्रम् अस्माकम् अष्टमाध्यायस्य तृतीयपादस्य भवति किन्तु इको यणचि इति सूत्रं षष्ठाध्याये एव अस्ति अतः बहु दूरात् ततः न आगच्छति अपि तु ङमो ह्रस्वाद् अचि ङमुन् नित्यम्
नमो ह्रस्वाद् अचि इति सूत्रेण अत्र अचि आगच्छति। एतावता अस्माभिः यत् पठितम् अच सन्धौ तत्र सर्वत्र अचि इत्यस्य पदं कुतः आगच्छति स्म? एको यणचि इत्यतः, किन्तु अत्र एको यणचि इत्यतः अचि न आगच्छति, किन्तु ङमो ह्रस्वाद् अचि ङमुन्नित्यम् इति सूत्रेण अचि इति पदम् आगच्छति। यतोहि एतत् अष्टमाध्यायस्य अस्ति। एषा संख्या इत्यादिकमपि द्रष्टव्या, तत् बहु लाभाय भवति अस्माकं। मय उयो वो वा इति अस्ति। पुनः मयः इति पञ्चम्यन्तं पदमस्ति, अतः का परिभाषा आगच्छति अत्र? तस्मादित्युत्तरस्य इति एषा परिभाषा यद्यपि विविच्य अस्माभिः न दृष्टा, यदा क्रमानुसारम् आयास्यति तदा ज्ञास्यामः। तर्हि मयः इत्यस्य अर्थः भवति मयः परस्य, मयः परस्य इत्यर्थः भवति, मयः परस्य। पुनः उयः इति षष्ठ्यन्तम् अस्ति, उयः, उय इत्यस्य षष्ठ्यन्तं रूपमिदम्, अतः उय इत्यस्य कः अर्थः भविष्यति? आम्, तर्हि उयः इत्यस्य अर्थः कः भविष्यति? उयः स्थाने इति भविष्यति खलु। मयः परस्य उयः स्थाने इति वक्तुं शक्नुमः, न वदामः चेदपि स्थानार्थः आगच्छति। मयः परस्य उयः स्थाने वः भवति। वः इति आदेशबोधकं पदं। वः इत्युक्ते वकारः भवति, वकारः भवति, किन्तु कदा वकारः भवति? एकम् इतोपि कण्डीशन् वर्तते, अचि इति। अचि इति सप्तम्यन्तं पदं भवति, अतः अस्य अर्थः कः भविष्यति? अचि परे। आम्, कया परिभाषया? तर्हि अचि परे, अचि परे। इदानीम् अस्य स्थितिं पश्यामः। पश्यन्तु, एतत् मार्जयामि। अत्र किम् उक्तं? मयः परस्य, अत्र मय भवतु, पुनः उयः, अत्र उय् भवतु। उयः वकारः भवति इत्युक्तं, किन्तु कदा? अचि परे, अत्र अच् अपेक्षितम्। अस्तु, एतत् सूत्रस्य एषा स्थितिः अस्माकं पार्श्वे आगता। पुनः अत्र मय इति प्रत्याहारः भवति। मय इति कः? प्रत्याहारः। मय प्रत्याहारे के वर्णाः आगच्छन्ति? यमगणनमस्ति, तर्हि य त्यक्त्वा म इत्यतः आरभ्य पुनः कपय पर्यन्तं। तर्हि प्रायः सर्वोऽपि वर्गीयः अक्षरः व्यञ्जनं वा आगच्छति। अस्तु, यकारं त्यक्त्वा, यकारं त्यजामः, यतोहि यमगणनमस्ति, पुनः य इति त्यक्तम् अत्रैव। अस्तु, तर्हि य इति न भवति। पुनः अन्ये सर्वेपि कवर्ग, चवर्ग, टवर्ग, तवर्ग, पवर्गाः, सर्वोऽपि अक्षरः, प्रथमाक्षरः, द्वितीयाक्षरः, तृतीयाक्षरः, चतुर्थाक्षरः वर्गाणां, पुनः पञ्चमाक्षरः अपि वर्गाणां गृह्यते, किन्तु कं विहाय? यकारं विहाय। आम्, यकारं विहाय सर्वोऽपि पञ्चमाक्षरः अपि आगच्छति। अतः सर्वोऽपि अत्र वर्गीयव्यञ्जनम् अत्र आगच्छति। पुनः ततः परे यदि उय प्रत्याहारः उय इति भवति, उय इति इत्युक्ते चादिगणे पठितम् अस्ति एतदपि उय। ततः परे यदि अच् अस्ति चेत् अस्य वकारादेशः भवति। अयं वकारादेशः किमर्थं विधीयते इति चेत्, एतावता अस्माभिः चादिगण पठितशब्दानां का संज्ञा कृता? असत्त्वार्थे निपात संज्ञा कृता खलु। पुनः अयम् एकाच निपात भवति खलु, एकाच अस्ति, अतः का संज्ञा भविष्यति? प्रक्रिय संज्ञा भविष्यति। केन सूत्रेण?
केन सूत्रेण? आम्, निपात एका जनाङ् इति सूत्रेण। पुनश्च यदि प्रगृह्य संज्ञा भविष्यति तर्हि अस्य वकारादेशः कदापि न भविष्यति खलु। प्रगृह्य संज्ञा भवति चेत् प्लुत प्रगृह्य अचि नित्यम् एकमेव कार्यम् अस्तु, तर्हि प्रकृतिभावः एव सर्वदा भविष्यति। किन्तु अस्माभिः वकार घटितम् अपि उयः रूपम् इष्टम् अस्ति, प्रयोगे दृश्यते। अतः मया उयो वो वा इति पृथक्तया सूत्रं कृतं यत् उयः वकारादेशः भवतु कदा मयः परस्य। किन्तु एतद् विकल्पेन कार्यं करोति, अतः एकस्मिन् पक्षे तु एतद् भविष्यति, पुनः एकस्मिन् पक्षे न भविष्यति। यदा न भविष्यति तदा उयः निपात संज्ञानन्तरं प्रगृह्य संज्ञा पुनः प्लुत प्रगृह्य अचि नित्यम् इत्यनेन प्रकृतिभावः। अस्तु, इदानीम् उदाहरणं पश्यामः। अस्य सूत्रस्य अर्थः स्पष्टः खलु? सूत्रार्थः स्पष्टः? अस्तु, उदाहरणं पश्यामः। उदाहरणम् अस्ति किम् उय इति अस्ति। अत्र यकारस्य इति संज्ञा भवति, यतोहि गणपाठः उपदेशः अस्ति खलु, अस्माभिः उक्तमासीत्। अतः गणे अयं पठितः चेत् उपदेशः भवति। अत्र यकारस्य इति संज्ञा केन सूत्रेण? वदन्तु। अलस्य इत्यनेन। अस्तु, तर्हि अत्र पश्यन्तु, एकः विषयः इतोपि वक्तव्यः अस्ति, इत्युक्ते चादयो असत्त्वे। अत्र नय समासः कृतः। नयः अर्थद्वयम् उक्तमासीत् मया। कः अर्थः उक्तः आसीत् स्मर्यते खलु? प्रसज्य एवं पर्युदासः। आम्, प्रसज्य पर्युदासश्च। एतद् अर्थद्वयम् अस्माभिः स्वीक्रियते। अतः असत्त्व, चादयो असत्त्वे इति अस्ति। तत्र असत्त्व इति पदेन प्रसज्य प्रतिषेधः गृह्यते। कः प्रतिषेधः गृह्यते? प्रसज्य प्रतिषेधः। तेन सत्त्वम् अर्थः मा भवतु इत्येव उक्तम्। अन्यः कः अर्थः भवतु कः न भवतु इति नोक्तम्। अस्तु, तर्हि अनर्थक ये निपाताः भवन्ति। असत्त्वार्थ इत्युक्ते सत्त्वभिन्नः अर्थः कश्चन भवितुम् अर्हति। पुनः अनर्थकः अपि यदि अस्ति तर्हि तस्य निपातसंज्ञा क्रियते। अत्र उ इति अनर्थक निपातः भवति। अस्तु, अतः तथापि अनर्थकः भवति तदापि अस्य चादयो असत्त्व इत्यनेन निपातसंज्ञा भवति। केवलम् अत्र अस्माभिः किम् अपेक्षितं? त्वं न। एतत् अवधेयम्, अग्रे एतस्य प्रयोगः भविष्यति। अस्तु, इदानीम् अस्माकं किम् अस्ति इत्युक्ते किम् अस्ति, पुनः उय अस्ति। तर्हि अत्र उ इति अवशिष्टम्। किम् अस्ति? उ अस्ति, पुनः उक्तम् अस्ति। अत्र पश्यन्तु, अत्र मय प्रत्याहारः अस्ति वा? मकारः मय प्रत्याहारे आगच्छति। अस्तु, तर्हि अयं मय अस्ति इति वक्तुं शक्यते। मयः परस्य अयम् उकारः उय अस्ति खलु? उय अस्ति, उयः एव उकारः अस्ति, अतः उय अस्ति। उयः वकारः भवति, किन्तु कदा? अत्र अच् अस्ति वा? उकारः अच् आयाति, आगच्छति खलु, अतः अत्र अच् अपि अस्ति। पुनः मय अस्ति, तदनन्तरम् उय अस्ति, पुनः अच् अस्ति। अतः अस्य कः आदेशः भविष्यति? उयः वकारादेशः भविष्यति। अस्तु, वकारः पश्यामः। व अस्ति, पुनः मेलयामः चेत् किं व उक्तम्। अत्र पश्यामः किं दत्तं, किं भुक्तम्। अस्तु, अत्र मेलयामः चेत् साक्षात् किं भुक्तम् इति आगच्छति। सर्वमपि मेलयामः चेत्। अस्तु, किं रूपम् आगच्छति? किं भुक्तम्, भुक्तम्। अस्तु, एतदागतं खलु? एतत् रूपम् अस्माकम् अत्र दत्तमस्ति, किं भुक्तम् इति। अस्तु, पुनः पश्यामः, यदि किं भुक्तम् इति एकं रूपम् अस्ति,
पुनः किम् उयि उक्तम् एतत् मार्जयामि। एतत् रूपं कदा आगतं यदा मया उयो भोवा इति सूत्रं प्रवृत्तं। किम् उक्तम् किन्तु अनेन विकल्पेन कार्यं क्रियते अतः एकस्मिन् पक्षे वकारादेशः न भविष्यति। अस्तु एकस्मिन् पक्षे वकारादेशः चेत् किम् उक्तम् इति रूपम् किन्तु एतत् मया उयो भोवा इति विकल्पेन कार्यं करोति अतः एकस्मिन् पक्षे वकारादेशः न भविष्यति। तस्मिन् पक्षे किं भविष्यति उय इत्यस्य सामान्येन यत् कार्यं प्राप्तम् इत्युक्ते किं कार्यं प्राप्तं चेत् चादयो असत्त्वे इत्यनेन निपातसंज्ञा प्राप्ता अस्ति खलु। चादयो असत्त्वे इत्यनेन निपातसंज्ञा भविष्यति पुनः निपात एका जनाङ्ग इत्यनेन प्रगृह्यसंज्ञा भविष्यति पुनश्च प्लुत प्रगृह्या अचिनित्यम् इत्यनेन प्रकृतिभावः भविष्यति। अस्तु किमपि कार्यं न भविष्यति। अतः किम् उ उक्तम् इति अस्ति मेलयामः चेत् व्यञ्जनं स्वतन्त्रं प्रायः न प्रयुज्यते चेत् वरम् अतः किमु पुनः उक्तम्। किमु उक्तम् इति रूपम् आगच्छति। अस्तु आं वदन्तु। किमुक्तमस्ति अत्र मकारात् परं आं दीर्घसन्धेः विषयः आगच्छति किन्तु प्रकृतिभावकरणस्य पश्यन्तु यदि इदानीं पुनरपि दीर्घसन्धिः करिष्यते चेत् प्रकृतिभावविधानं निष्फलं भवति खलु। पुनरपि यदि प्रकृतिभावानन्तरं दीर्घसन्धिः क्रियते चेत् प्रकृतिभावविधानं निष्फलं भवति किन्तु तद् अस्माभिः नित्यं क्रियते प्रकृतिभावः अतः प्रकृतिभावानन्तरं किमपि कार्यं न भविष्यति। किमिति अदसोमात् किं वदति वदन्तु। हाँ तो तर्हि तत्र किम् अदस शब्दावयव मकारात् परे तर्हि अत्र अदस शब्दः कुत्र दृश्यते अस्ति वा। अदस शब्दः नास्ति अतः अदसोमात् इत्यस्य विषयः नास्ति। अस्तु एतत् भवता एवमपि प्रयोक्तुं शक्यते किन्तु अत्र अस्माभिः किं कृतं मय परस्य उय भवति चेत् अचि परे विकल्पेन वकारादेशः क्रियते। यदि उकारादेशः न कृतः चेत् निपातसंज्ञा भवति प्रगृह्यसंज्ञा भवति एतस्य पुनः प्रकृतिभावः भवति प्लुत प्रगृह्या अचि नित्यम् इत्यनेन। तर्हि प्रगृह्यसंज्ञा अत्र कस्य अस्ति अस्य अस्ति खलु प्रगृह्यसंज्ञा अस्ति। पुनः प्रकृतिभावः कदा भवति प्रगृह्यसंज्ञकानन्तरम् अच् अस्ति चेदेव प्रकृतिभावः खलु। तर्हि प्रकृतिभावः वस्तुतः कुत्र जातः अत्रैव तु जातः अस्ति। अस्तु उभयोः मध्ये एव प्रकृतिभावः जातः अस्ति। प्रकृतिभावः अत्र जातः पुनः वयं यदि अत्रैव पुनः दीर्घकार्यं कुर्मः चेत् प्रकृतिभावविधानं व्यर्थं भवति अतः अत्र दीर्घकार्यं न प्रवर्तते। एतद् यद्यपि अस्माभिः किमु उक्तम् इति अस्ति चेत् अत्र संशयः न धरणीयः यत्र अत्रैव प्रकृतिभावः जातः अस्ति इत्येव ज्ञेयम्। यतोहि उकार पुनः अच् अस्ति खलु प्रगृह्य अचोः अचान् मध्ये एव तु प्रकृतिभावः भवति प्लुत प्रगृह्य अचि नित्यम् इत्यनेन अतः प्रकृतिभावः अत्रैव जातम् अस्ति। उकारस्य तु केवलं व्यञ्जनेन सह मेलनं कृत्वा लिखितम्। अत्र किमपि कार्यं वस्तुतः न जातम् अस्ति नास्ति खलु। अत्र किमपि कार्यं नास्ति कार्यं तु अत्रैव प्रकृतिभावकार्यं जातम् अस्ति अतः दीर्घकार्यं न भविष्यति। स्पष्टं खलु। अस्तु तर्हि अद्य एतावदेव त्यजामः। आं वदन्तु। आम् विभक्तिवचनम् उपरि बहु अस्ति किमिति। आम् मयोन्युगो वा इत्यत्र बहु इत्यस्य